अम्भोधिमध्ये रविकोज्झकेन प्रभां तदास्यास्त्रितजेव मध्ये ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु विराजयोगस्य फलेन साक्ष्यं दधाति नमः कुमाराय तस्मै ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु योतीतकाले स्वमात् गृहीत्वा श्रुतिं करोज्जन्न जीवान् स्वकाले ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु यस्यांश्च जीवेन सम्प्राप्नुवन्ति द्विभागजीवांश्च समैककाले ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु प्रचोदयान्यादहृदिस्त्यदेन मन्त्राण्यजीवं प्रकटीकरोति ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु बान्धव्यकल्लोलहृद्वारिधूरे विमानमागार्गस्य च करोति ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु सद्दीक्षया शस्त्रशब्दस्मृतिर्हृत् वातांशच्छिन्नातनुभूतिरूपम् ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु दीक्षाविधिज्ञानचतुर्विधान्य प्रचेतयान्मन्त्रदैवात् वरस्य ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु गोड्यद्बुधै शब्दभिरेव मन्त्रैः तत्त्वाशुकं गच्छित यस्य पादम् ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु स्वस्लाधिकारश्च विमुक्तदेवाः शीर्षेण संयोगयेत् यस्य पादम् ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु हुंकारशब्देन सृष्टिभावं जीवस्य दत्तं स्वररेण येन ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु वीराजपत्रस्थकुमारभूतिं यो भक्तहस्तेन संस्वीकरोति स्वसर्भुवत् समवाप्तिपूर्ण भवेत्ति संजाति तं दीर्घमायुः ये दृश्यानुग्रह भासिताय साकस्य कोलाय वै षण्मुखाय ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु।